श्री शनि स्तोत्रम्। ओम अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदाने लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहु स्तोत्रम्। ओम अस्य श्री राहु स्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसाद सिद्ध्यर्थे जपे विनियोगः। काश्यप उवाच शृण्वन्तो मुनयः सर्वे राहु प्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजां मासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं सदम्। हुत्येवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन
रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नोग्रान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्रीकेतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीशनिस्तोत्रम्। ॐ अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो रगेन्द्र
गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपुवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे षष्टिक्षदष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीशजामासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्यौ दष्टोत्तरं शतं हुत्येवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नुग्रान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा
सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्रीकेतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्वर स्तोत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप् छन्दः शनैश्वर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथवभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्र पशवो मृगेन्द्र वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय।
तिलैर्यवैर्मासगुणान्नदाने लोहेन्यनीलाम्बरदानतो वा प्रीणाति मन्त्रेर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रै पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपउवाच शृण्वन्तो मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रय्यां शीर्षजामासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं शतं। हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नोग्रान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान्। स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् मवाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्री केतुस्तोत्रमहामन्त्रस्य
वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदाने लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति
तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यवः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपउवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजां मासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं शतं हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नोग्रान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्या सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्री केतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः
तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठकः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीशनिस्तोत्रम्। ॐ अस्य श्री शनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः
पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहुस्तोत्रम्। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपुवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले। भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः। 12 नामानि नित्यं यो नियतः पठेत्। जपत्वा तु प्रतिमां रय्यां शीशजामासु संस्थितां। नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः। विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात्। तन्मन्त्रेणैव जुह्याद्यौ दष्टोत्तरं शतं। हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकम्। सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नुग्रान् निवारय। कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान्। स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा। सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः। आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्री केतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः
पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्खधाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषोरगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदाने लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रेर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीराहु स्तोत्रम्। ॐ अस्य श्री राहु स्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपुवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं
विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजामासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं शतं हुत्यैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नुग्रान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना श्रीकेतुस्तोत्रम् ॐ अस्य श्री केतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां
कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्वर स्तोत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप् छन्दः शनैश्वरप्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कौणान्तको रौद्रयमूथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरा किं पुरुषो रगेन्द्र गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्र वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कौणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्वरकृता पीडा न कदाचित् भविष्यति। श्रीराहु स्तोत्रम्। ॐ अस्य श्री राहु स्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे जपे विनियोगः। काश्यपुवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजङ्गे शस्तीक्ष्णदृष्टः क्रूरकर्माग्रहाधिपः। द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रय्यां शीर्षजां मासु संस्थितां नीलैर्गन्धाक्षतैर्पुष्पैः
भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुह्याद्याौ दष्टोत्तरं शतं हुत्येवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहुकरालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजिता सिंहवाहनमस्तुभ्यं सर्वान्नोग्रान् निवारय कृपाणफलकाहस्त त्रिशूलिन्वरदायक गरलातिगरालास्य गदाम्ने नाशयात्खिलान् स्वरभानु सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामानमवाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठनुदिनं स्तवराजमेतं मृत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगा सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। ॐ अस्य श्रीकेतुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद्गुह्यतमं केतु ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्धाने विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिस्संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्।